नमः याद इषस्यवतमः शिवम् बभूवदेतनः शिवासरव्या यातपतया नो रुद्रमणया याते रुद्रशिवातनो रघोरा पापकासिनी तयानस्तनुभासन्तमया गिरिसन्ता विजागसीः यामिषम् गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गरित्रदाम् गुरुमाहिपुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिसाच्चावधामसि यथा नः सर्वमिज्जगदक्ष्मकम् सुमना असुधु अध्यभोजदवक्ता प्रथमो दैव्यो विषगु अहेगस्य सर्वान्यन्भयन् सर्वास्तया तथान्यः असौ यस्ताम्रौ अरुण उतमभृश्मङ्गलः एते माकम् रुद्राभितो दिक्षस्रता सहस्रशो वैशाखम् हेडयीमहे असय्योपसर्पति नीलग्रीवो विलोषितः उदैनम् गोपा अदृशन्नदृशन्नदहार्यः उदैनम् विश्वाभूतानि सुदृष्टो मृडयाजनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहम् तेभ्यो करम् नमः प्रमुञ्च धन्वनत्स्वमुभयोरार्त्नयोर्ज्याम् याश्च ते हस्ते शवपराता भगवो